ശ്രീമൻ നാരായണീയം മുപ്പത്തിയാറാം ദശകം പരശുരാമചരിതം पुत्रदया पुरा त्वमनसूयायां हि दत्ताभिधो जातः शिष्यनिबद्धतन्द्रितमना स्वस्थश्चरन् कान्तया दृष्टो वा भक्ततमेन हेहयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददिथ स्वेनैव चान्दे वधम् सत्यम् कर्तुम् अथार्जुनस्य च वरम् तच्छक्तिमात्रानतम् ब्रह्म द्वेषि तदाखिलम् नृपकुलम् हन्तुम् च भूमेऽर्भरम् सञ्जात जमदग्नितो भृगुकुले त्वं रेणुगायं हरे रामो नाम तदात्मजेष्वरजः पित्रो राधास्सम्मदम् लब्धाम्नायगणश्चतुर्दशमया गन्धर्वराजे मनागासक्ताङ्किल मातरं प्रतिपितु क्रोधाकुलस्याज्ञया ताताज्ञादिगसोदरैः सममिमां छित्त्वाथ शान्दाल् पितुस्तेषाम् जीवनयोगमापिथ परम् माता च तेदाध्वरान् पित्रा मातृमुदे प्रस्थायाथ भृगोर्गिरा हिमगिरावाराध्य गौरीपतिं लब्ध्वा तत्परशुं तदुक्तदनुगच्छति महास्त्राधिकं प्राप्नो मित्रमथाकृतव्रणमुनिं प्राप्यागमः स्वश्रमम् आखेटोपगतोऽर्जुनः सुरगवी सम्प्राप्त सम्बद्गणैस्त्वत्पित्रा परिपूजित पुरगतो दुर्मन्त्रिमाच पुनः गाम् क्रेतुम् सजीवन्ययुङ्क्त कुधिया तेनापि रुन्धन् मुनिप्राणक्षेव सरोष गोहद च मूच शुक्रोज्जीवित तादवाक्यचलितक्रोधाथ सख्यासमं बिभ्रध्यात महोदनोपनिकेतम् चापम् शरान् आरूढ सह वाहयन्द्रिगरथम् माहिष्मतीमाविशन् वाग्भिर्वल्समदाशुशिक्षितिवतौ स्तुथा सङ्गरम् पुत्राणामयुतेन सप्तदशभिश्चाक्षमुहिणीभिर्महासेनानीभिः अनेकमित्रनिवहैर्व्याजृम्भितायोधन सद्यस्त्वत्ककुठारबाणविदलं निःशेषसैन्योल्करो भीतिप्रदृतनष्टशिष्टतनयस्त्वाम् आपदद्धे हया लीलावारितनर्मदा जलवलल्लङ्केश गर्वापह श्रीमद्बाघुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुं चक्रे त्वं वैष्णवेऽपि विफले बुद्ध्वा करिं त्वा मुदा ध्यायन्तं चितसर्वदोषमवधी सोगाल्परन्दे पदम् भूयो मर्षितः हयात्मजगणैस्तादेहदे रेणुकामाग्नानां हृदयम् निरीक्ष्य बहुशोव घोरम् प्रतिज्ञाम् बगन् ध्यानानीतरथायुधस्त्वमकृथा विप्रद्रुह क्षत्रियान् दिक्चक्रेषु कुठारयन् विशिखयन् निक्षत्रियां मेदिनी तातोज्जीवनकृन्दृपालकुलम् त्रिःसप्तकृत्वो जयन् सन्दर्प्याथ समन्दपञ्चगमहारक्तहरदौ गे यज्ञेक्ष्मामपि काश्यवादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णोमुं निहनिष्यतीति शमिता युद्धात्कुमारैर्भवान् न्यस्यास्त्राणि महेन्द्रभूभृति तपस्तन्वन् पुनर्मर्जिताम् गोकर्णावधिसागरेण धरणीं दृष्ट्वा अर्थितस्तापसैः ध्यातेश्वासधृतानलास्त्रचकितं सिन्धुं स्रुवक्षेपणादुत्सार्योद्धृतकेरला भृगुपते वाते च संरक्ष